రాధాకృష్ణ కళాక్షేత్ర విద్యార్థులు नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दरिषु शिवतमा शिवं बभूव ते धनुः शिवाशरव्याय तमतया नो रुद्रवृणया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशी या विषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुर्वाहि पुंसीर्पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाखुं हेरलीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्मुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्याम् याश्च देहस्तरिषभः पदाता भगवो वपा अवतत्यधनुस्त्वगुं सहस्राक्षशते शुभे निषेधशल्यानां मुखा शिवो नः सुमना भव विद्यन् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येशव आभुरस्य निषङ्गतिः या देहेतिर्मीढुष्टमहस्ते बभूव ते धनुः ययास्माद्विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नागताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यान्तव धन्वने परिते धन्वनो हेतिरस्मात्
हन्तये वारिवस्कृताय औषधीनां पदये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पदये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पदये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पदये नमो नमः प्रकुभाय निषङ्गिणे सेनानां पदये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पदये नमो नमो मञ्चते परिमञ्चते स्थायूनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः सृगाविभ्यो द्विभागुंसभ्यो उष्णतां पदये नमो नमोऽसि मध्यो नक्तञ्चलभ्यः प्रभृन्तानां पदये नमो नम उष्मीषिणे गिरिजलाय कुलुञ्चानां पदये नमो नम इषुमध्यो धन्वानिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो चाग्रभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषवृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वरिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः
शन्ताय च नमः कोऽप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हर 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 ॐ नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तेत्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः षष्ट्याय च भेन्याय च नमः सिगत्याय च प्रभात्याय च नमः इलिन्याय च प्रपत्याय च नमः किबुंशिराय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमः स्तल्प्याय च वेद्याय च नमः काट्याय च गह्वरेष्ठाय च नमो प्रलयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः पूर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो भक्तिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणतेभ्यो नमो विचिन्वत्येभ्यो नमः आनिर्हरेभ्यो नमः आमीवत्येभ्यः द्रावे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनामवत् या ते रुद्रशिवा तनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोदनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुरायते पिता ददश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वदेपितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो घोषमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभावितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुन्नमस्मे ते अस्तु रक्षा च नो अधि च देव प्रोभ्यत
मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा भगवध्यस्तनुश्रवीणस्तोकायतनयाय मृडया मीदृष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं दिव्रजागहि विविधविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुप्तेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधे सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वदन्वानि दन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाशितिकण्ठाः शर्वाधः क्षमाचराः नीलग्रीवाशितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कबन्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्पतिरक्षय ऐलभृदायभ्युदः ये तीर्थानि प्रचलन्ति शुगावन्तो निषङ्गिनः य एतावन्तश्च भूयागुन्तश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि दन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि ये चावन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचे दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विष्मो यश्च नो द्वेष्टितं भोजं मे दधामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविभवन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु अग्निश्च भैन्द्रश्च मे सोमश्च भैन्द्रश्च मे सविता च भैन्द्रश्च मे सरस्वती च भैन्द्रश्च मे पूषा च भैन्द्रश्च मे बृहस्पतिश्च भैन्द्रश्च मे मित्रश्च भैन्द्रश्च मे वरुणश्च भैन्द्रश्च मे त्वष्टा च भैन्द्रश्च मे धाता च भैन्द्रश्च मे विष्णुश्च भैन्द्रश्च मे श्विनो च भैन्द्रश्च मे मरुतश्च भैन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च भैन्द्रश्च मे अन्तरिक्षं च भैन्द्रश्च मे द्यौश्च भैन्द्रश्च मे द्विजश्च भैन्द्रश्च मे बोधा च भैन्द्रश्च मे प्रजापतिश्च भैन्द्रश्च मे Shiva.
ओम नमः शिवाय. हर हर महादेव शंभो शंकर. हर हर महादेव शंभो शंकर. ताजम तगदजनु तजम तगदजनु ताजम तगदजनु